द्वात्रिंशः सर्गः वित्तविश्रानुनं ततश्शासनमाज्ञाया भ्रातुश्शुभतरं प्रियं गत्वा सा प्रविवेशाशो सुयज्ञस्य निवेशनं तं विप्रमज्ञगारस्थं वन्दित्वा लक्ष्मणोऽब्रवीत् सखेभ्यागच्छ पश्य त्वं वेश्मदुष्करकारिणः ततः सन्ध्यामुपास्याशु गत्वा सौमित्रिणा सह जुष्टं तत् प्रविशल्लक्ष्या रम्यं रामनिवेशनं तवागतं वेदविदं प्राञ्जलिस्सीतया सह सुयज्ञमभिचक्राम राघवोऽग्निमिवार्चितं जातरूपमयैर्मुख्यैरङ्गदैः कुण्डलैः शुभैः सहेमसूत्रैर्मणिभिः केयूरैर्वलयैरपि अन्यैश्च रत्नैर्बहुभिः काकुत्स्थः प्रत्यपूजयत् सुयज्ञञ्च तदोवाच रामः सीता प्रचोदितः हारञ्च हेमसूत्रञ्च भार्यायै सौम्यहारया रशनां चाधुना सीता दातुमिच्छति ते सखे अङ्गदानि विचित्राणि केयूरानि शुभानि च प्रयच्छति सखे तुभ्यं भार्यायै गच्छति वनं पर्यङ्कमग्र्यास्तरणं नानारत्नविभूषितं तमपीच्छति वैदेही प्रतिष्ठापयितुं त्वयि नाम शत्रुञ्जयो नाम मातुलो यन्ददो मम तन्ते निष्कसहस्रेण ददामि द्विजपुङ्गवा इत्युक्तस्य हि रामेण सुयज्ञः प्रतिगृह्य तत् रामलक्ष्मणसीतानां प्रयूयो जाशिवः शिवाः अथ भ्रातरमव्यग्रं प्रियं रामः प्रियं वदं सौमित्रिं तमुवाचेदं ब्रह्मेव त्रिदशेश्वरम् आगस्त्यं कौशिकञ्चैव तावुभौ ब्राह्मणोत्तमौ अर्चयाहूय सौमित्रे रत्नैः सस्यमिवाम्भुभिः तर्पयस्व महाबाहो गोसहस्रैश्च मानदा सुवर्णे रजतश्चैव मणिभिश्च महाधनैः कौसल्याञ्च सुमित्राञ्च भक्तः पर्युपतिष्ठति आचार्यस्तैत्तिरीयाणामभिरूपश्च वेदवित् तस्य यानञ्च दासीश्च सौमित्रे सम्प्रदापय कौशेयानि च वस्त्राणि यावत्तुष्यति सद्विजः सूतश्चित्ररतश्चार्यः सवया शुचिरोषितः तोषयैनं महार्हैश्च रत्नैर्वस्त्रैर्धनैस्तथा पशुकाभिश्च सर्वाभिर्गवां दशरथेन च ये च मे काठकालापा बहवो दण्डमानवाः नित्यस्वाध्यायशीलत्वानन्यत् कुर्वन्ति किञ्चन अलसास्वादुकामाश्च महतां चापि सम्मताः तेषामशीतियानानि रत्नपूर्णानि दापय शालिवाहसहस्रञ्च द्वेषते भद्रकांस्तथा व्यञ्जनार्थञ्च सौमित्रे गोसहस्रमुपाकुरु मेखलीनां महासङ्घः कौसल्यां समुपस्थितः तेषां सहस्रं सौमित्रे प्रत्येकं सम्प्रदापय अम्बा यथा च सा नन्देत कौसल्या मम दक्षिणां तथा द्विजान्तीं स्तान् सर्वान् लक्ष्मणार्चय सर्वशः ततः स पुरुषव्याघ्रस्तध्वनं लक्ष्मणः स्वयं यथोक्तं ब्राह्मणेन्द्रेणामाददाद्धनदो यथा अथाब्रवीद्भाष्पकलांस्तिष्ठस्तश्चोपजीविनः सम्प्रदाय बहुद्रव्यमेकैकस्योपजीवनं लक्ष्मणस्य च यद्वेश्म गृहञ्च यदिदं मम अशून्यं कार्यमेकैकं यावदागमनं मम इत्युक्त्वा दुःखितं सर्वं जनं तमुपजीवितम् उवाचेदं धनाध्यक्षं दानमानीयतामिति ततोऽस्य धनमाजक्रुः सर्वमेवोपजीविनः स राशिः सुमहांस्तत्र दर्शनीयो दृश्यता ततः स पुरुषव्याघ्रस्तद्धनं सह लक्ष्मणः द्विजेभ्यो बालवृद्धेभ्यः कृपणेभ्यो ह्यतापयत् तत्रासीत् पिङ्गलागार्भ्यस्त्रिजटो नाम वैद्युजः उञ्छवृत्तिर्वने नित्यं फालकुद्दाललाङ्गली न वृद्धं तरुणी भार्या बालानादाय दारकान् अब्रवीत् ब्राह्मणं वाक्यं दारिद्र्येणाभिपीडिता अपास्य फालं कुद्दालं कुरुष्व वचनं मम रामं दर्शय धर्मज्ञं यदि किञ्चिदवाप्स्यसि भार्यया वचनं श्रुत्वा शाटीमाच्छाद्य दुश्छदां स प्रातिष्ठतपन्थानं यत्र नामनिवेशनं भृङ्गवङ्गिरस्समं दीप्त्या त्रिजटं जनसंसदि आपञ्चमायाः कक्ष्यायानैनं कश्चिदवारयत् स राजपुत्रमासाद्य त्रिजटो वाक्यमब्रवीत् निर्धनो बहुपुत्रोऽस्मि राजपुत्रमहायशः उञ्चवृत्तिर्वने नित्यं प्रत्यवेक्षस्व मामिति तमुवाच तदा रामः परिहाससमन्वितं
गवां सहस्रमप्येकं न तु विश्राणितं मया परिक्षिपसि दण्डेन यावत्तावदवाप्स्यसि स शाटीं त्वरितः कट्यां सम्भ्रान्तः परिवेष्ट्यताम् आविध्य दण्डं चिक्षेप सर्वप्राणेन वेगितः सतीत्वा सरयूपारं दण्डस्तस्य कराच्युतः गोव्रजे बहुसाहस्रे पपातोक्षणसन्निधौ तं परिष्वज्य धर्मात्मा आतस्मात् सरयूतटात् आनयामासता गोपैस्त्रिजटायाश्रमं प्रति उवाच च ततो रामस्तं गार्म्यमभिसान्त्वयन् मन्युर्न खलु कर्तव्यः परिहासो ह्यहं मम इदं हि तेजस्तव यद्दुरत्ययं तदेव जिज्ञासितुमिच्छता मया इमं भवानर्थमभिप्रचोदितो वृणीष्व किं चेदपरं व्यवस्यते ब्रवीमि सत्येन न तेऽस्ति यन्त्रणा धनं हि यद्यन्मम विप्रकारणात् भवत्सु सम्यक् प्रतिपादनेन तन् मयार्जितं प्रीतियशस्करं भवेत् तत्सभार्यस्त्रिजटो महामुनिः गवामनीकं प्रतिगृह्य मोदितः यशो बलिप्रीतसुखोपबृंहिणीस्तदाशिषः प्रत्यवदन्महात्मनः स चापि रामः परिपूर्णमानसो महद्धनं धर्मबलैरुपार्जितं नियोजयामास सुहृज्जने चिरात् यथार्हसम्मानवचः प्रचोदितः द्विजसुहृद्भृत्य जनोऽथवा तदा दरिद्रभिक्षाचरणश्च योऽभवत् न तत्र कश्चिन्न बभूव तर्पितो यथार्हसम्माननदानसम्भ्रमैः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रकायां संहितायाम् अयोध्याकाण्डे वित्तविश्राणनं नाम 32 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।